श्रीनिवास प्रपदनस्तुतिः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्ताम् सदा हृदि। यत्कृपालेशमात्रेण सदोल्लसति सन्मतिः वेदान्तलक्ष्मणमुनिः सन्निधत्ताम् सदा हृदि। कवेरकन्यासुतटेति रम्ये श्रीवेणुगोपालसहाधिवासम् भक्तानुकम्पार्थकृतावतारम् श्रीनिवासम् शरणम् प्रपद्ये। कवेरकन्यासुतटेति रम्ये श्रीवेणुगोपालसहाधिवासम् भक्तानुकम्पार्थकृतावतारम् श्रीनिवासम् शरणम् प्रपद्ये। क्षेत्रे पवित्रे कृतशालिगोत्रे मुदा वसन्तम् सकलेष्टदम् हरिम् अपारसंसारसमुद्रसेतुम् रमानिवासम् शरणम् प्रपद्ये। कावेरिकाकूलसुशालिशाली श्रीसोसलेनाम्नि पुरे वसन्तम् ददानमासे चनकम् सुदर्शनम् लक्ष्मीनिवासम् शरणम् वृणोऽहम्। महीसुराराधितपादपद्मम् पद्मानिवासम् करुणालुमार्तिहम् अस्मद्गुरूदारपरम्पराभिः संसेवितम् तम् शरणम् व्रजामि। नमस्ते नमस्ते कटिन्यस्तपाणे सदा दर्शितात्मीयपादैकपाणे स्थिराम् देहि भक्तिम् भवत्पादपद्मे प्रदेहि श्रियम् निश्चलाम् श्रीनिवास। पञ्चपद्याम् स्तुतिम् भक्तिपद्यामाश्रित्य यः पठेत् गोपालगीताम् सततम् लभेतात्मेप्सितम् फलम्। पञ्चपद्याम् स्तुतिम् भक्तिपद्यामाश्रित्य यः पठेत् गोपालगीताम् सततम् लभेतात्मेप्सितम् फलम्। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।